नमः। ओं नमो भगवते वासुदेवाय। अथ चतुर्थोऽध्यायः। श्रीशुकुवाच नाभागो नभगावत्यं यं तदं भ्रातरः कविं यविष्टं व्यभजन्तायं ब्रह्मचारिणमागतं भ्रातरो अभाक्तकिं मह्यं भजाम पितरं तव त्वाममार्या सदा भाक्षुर्मा पुत्रगदधाधृताः इमे अङ्गिरसत्सत्रमासदेऽद्य सुमेधसः षष्ठमुपेत्याः कवे मुह्यन्ति कर्मणि तास्त्वं शंसयः सुप्ते त्वे वैश्वदेवे महात्मनः त्वे सूर्यन्दो धनं सत्रपरिशेषितमात्मनः दास्यन्ति ते तदान् गच्छा तदा सकृतवान् यदा तस्मै दत्त्वा ययुस्वर्गं ते सत्रपरिशेषितं तं कश्चित् स्वीकरिष्यन्तं पुरुषः कृष्णदर्शनः उवाच उत्तरतो भीत्या ममेदं वास्तुकं वसु ममेदं ऋषिभिर्दत्तम् इति तर्किस्म मानवः स्यान्नौ ते पितरिप्रश्नः पृष्टवान् पितरं तदा यज्ञवास्तुगतं सर्वमुच्चिष्टं ऋषयः क्वचित् चक्रुर्विभागरुद्राय सदैव सर्वमर्हति रामागस्तं प्रणम्याः तवेश किल वास्तुकमित्याह मे पिता ब्रह्मन् शिरसा त्वां प्रसादे यत्ते पितावदद्धर्मं त्वं च सत्यं प्रभाषसे ददामि ते मन्त्रदृशे ज्ञानं ब्रह्म सनातनं गृहाण द्रविणं दत्तं मत्सत्रे परिशेषितं इत्युक्तान्तर्हितो रुद्रो भगवान् सत्यवत्सलः एतत्संस्मरेत् प्रातः सायं च सुसमाहितः कविर्भवति मन्त्रज्ञो गतिं चैव तदात्मनः नाभागादम्बरीशो भून्महाभागवतकृती नास्पृशत् ब्रह्मशापोऽपि यं न प्रतिहतः क्वचित् राजोवाच भगवन् श्रोतुमिच्छामि राजर्षे स्वस्य धीमतः न प्रादुर्यत्र निर्मुक्तो ब्रह्मदन्दो दुरत्ययः श्रीशुकुवाचाम्बरीशो महाभागः सप्तद्वीपवती महीम् अव्ययां च श्रियं लब्ध्वा विभवं चादुलं भुवि मेने अतिदुर्लभं पुंसा सर्वं तत्स्वप्नसंस्तुतं विद्वान् विभवनिर्वाणं नमो विशति यत्पुमान् वासुदेवे भगवती तल्भक्तेषु च साधुषु प्राप्तो भावं परं विश्वं येनेदं लोष्टवत्स्मृतं स वै वनकृष्णपदारविन्दयो भजामसि वैकुण्ठगुणानुवर्णने करो हरिर्मन्दिरमार्जनादिषु श्रुतिं जगाराच्युत सत्कदोदे मुकुन्दलिङ्गालय दर्शने दृशो तद्वृत्यगात्रस्पर्शेऽङ्गसङ्गमं घ्राणं च तत्पादसरोजसौरभे श्रीमत्तुलस्यारसनां तदर्पिते पादौ हरे क्षेत्रपदानुसर्पणे शिरो ऋषिकेशपदाभिवन्दने कामं च दासेन कामकाम्यया यदोत्तमश्लोकरिणाश्रयारतिः एवं सदा कर्मकलापमात्मनः परे धियज्ञे भगवत्यतोक्षजे सर्वात्मभावं विदधत्मही विवां तन्निष्ठविप्राभिहित शशासः ईजेष्वेदेतधियज्ञमीश्वरमहाविभूत्यो भुजिताङ्गदक्षिणैः तदैर्वसिष्ठासितगौतमादिभिर्धन्वन्यभिस्रोतमसौ सरस्वतीं यस्य क्रतिषु गीर्वाणैः सदस्यार्तिजोजनाः तुल्यरूपाश्चानिमिषः व्यदृश्यन्त्य सुवाससः स्वर्गो न प्राप्तितो यस्यावनुजैरमरप्रियः शृण्वद्भिरुपगायद्भिः उत्तमश्लोकचेष्टितम् समर्थयन्ति तान् कामाः स्वराज्यपरिभाविताः दुर्लभानाभिसिद्धानां मुकुन्दं हृदि पश्यतः स इत्थं भक्तियोगेनाथवो युक्तेन पार्थिवः स्वधर्मेण हरिं प्रीणन् सङ्गान् सर्वान् शनैर्यहो गृहेषु दारेषु सुतेषु बन्धुषु दिवोत्तमस्यन्तेन वाजिवत्तिषु अक्षय्यरत्नाभरणायुधादेषु अनन्दघोषेशकरोत सन्मते तस्मादहरिश्चक्रं प्रत्यनेकमयावह मेघान्धभक्तिभावेन प्रीतो भृत्याभिरक्षणम् आरिरादेषु कृष्णमहिष्यातुल्यशीलया युक्तसांवत्सरं वीरो दधारदादशी व्रतं व्रतान्ते कार्तिके मासे त्रिरात्रं समुपोषितः स्नातः कदाचित् कालिन्द्या हरिं मधुवने अर्चेत महाभिषेकविधिना सर्वोपस्करसम्पदाभिषिच्याम्बराकल्पे गन्धमाल्यार्पणादिभिः तद्गदान्धरभावेन पूजयामास केशवं ब्राह्मणाश्च महाभागान् सिद्धार्थान् अभिभक्तिनः गवारुपविषाणीनारूप्याङ्ग्रीणान् सुवाससामयशीलवयोरोल्सोपस्करसम्पदाम् प्राहिणो साधु विप्रेभ्यो गृहेषु निर्भुतानिशन् भोजयित्वादिजानग्रे स्वागन्नं गुणवत्तमं लब्धकामैरनुज्ञातापारणायोपचक्रमे तस्य तर्ह्यादिति साक्षात् दुर्वासा भगवानबोध तमानर्चादितिं भूपः प्रत्युद्धानासनार्हणैः यादयाभ्यवहाराय पादमूलमुपागतः प्रतिदन्त्य स तद्याज्ञां कर्तुमावश्यकं गतः निमज्ज बृहद्ध्यायन् कालिन्दीसलिले शुभे मुहूर्तार्धावशिष्टायां द्वादश्यां पारणं प्रति चिन्तयामास धर्मज्ञोतिजेस्तद्धर्मसङ्कटे ब्राह्मणादिक्रमे दोषो द्वादश्या यदपारणे यत्कृत्वा साधुवे भूया धर्मो वा नमान् स्पृशेत् अम्बसा केवलेनादा करिष्ये व्रतपारणं प्राहुरभक्षणं विप्राय अशितं नाशितं च तत् इत्यपप्राशिराजशिश्चिन्तयन् मनसाच्युतं प्रत्यजष्टकुरुश्रेष्ठतिजागमनमेव सः
दुर्वासाय विराकुला कृतावश्यकागतः राज्ञाभिनन्दितस्तस्य भुवदे चेष्टितं धिया मन्निना प्रचलद्घात्रो भृगुडीकुटिलाननः बुभुक्षितश्च सुधरा कृताञ्जलिमभाषदा अहो असिंशंसस्य श्रियोन्मत्तस्य पश्यत धर्मव्यतिक्रमं विष्णुः अभक्तस्येषमानिनः यो मामधिदेमायादमादित्येन निमन्त्र्य च आगत्वा भुक्तवासस्य सद्यस्य दर्शे फलम् एवं ब्रुवाणोल्कृत्य जडां रोषविदीपितः तया निर्ममे तस्मै कृत्याङ्कालानलोपमां तावदन्तीं ज्वलतीमसि हस्तामदा भुवं वेपयन्तीं समुद्वेक्ष्य न जजालपदाद्रवः प्राग्दिष्टं मृत्युरक्षायां पुरुषेण महात्मना ददाहरत्यान्तां चक्रं क्रुद्धाहिमिव पावकः तदाभिद्रवदुद्वेक्ष्या स्वप्रयासं च निष्फलं दुर्वासा दुर्विभीदो निक्षुप्राणविरीप्सया तमन्नधावद्भगवद्रदाङ्गं तावाग्निरुद्धोदशिखो यदा हि तदानुषक्तं मुनिरीक्षमाणो गुहामिविच्छु प्रससारमेरो दिशो न पक्ष्माभिपरान् समुद्रान् लोकान् सपाला स्मृतिवङ्कतः सह यदो यदो धावति तत्र तत्र सुदर्शनं दुष्प्रसहं ददर्श अलब्धनादस्य यदा कुतस्य सन्द्रस्तचित्तोरणमेषमाणः देवं विरिञ्चं समगाद्विदातात्मयो नेजित तेजसो मां ब्रह्मो आजा स्थानं मदीयं स विश्ववेदक्रीडावसाने दिवरार्थसज्ञे भ्रूभङ्गमात्रे निसंविदक्षोः कालात्मनो यस्य तिरो भविष्यति अहं भवो दक्ष भृगुप्रधानाः प्रदेशभूदेश सुरेशमुख्याः सर्वे वयं नियमं प्रपन्ना मूर्धन्यर्पितं लोकहितं वहामः प्रत्याज्ञातो विरिञ्चेन विष्णुचक्रोपदापिनः दुर्वासा शरणं यादा शर्वं कैलासवासिनः श्रीरुद्रवाच वयं न नादप्रभवामूनि यस्मिन् वरेण्यप्याजजीवकोशाः भवन्ति कालेन भवन्ति ईदृशाः सहस्रशो यत्र वयं भ्रमामः अहं सनत्कुमारश्च नारदो भगवान् च कपिलो बालरतमो देवलो धर्मासुरिः मरीचिप्रमुखाश्चान्ये सिद्धेशा पारदर्शनाः विदामन वयं सर्वे यन्मायां मायावृताः तस्य विशेषरस्येदशस्त्रं दुर्विशरं हिनः तमेव शरणं याहि हरिस्तेषं विदासिते ततो निराशो दुर्वासाः पदं भगवतो ययो वैकुण्ठाख्यं यदध्यास्य श्रीनिवासश्रियासः सन्दह्यमानोदितशस्त्रवन्निना तत्पादमूले पतितः स वै वधुः आहाच्युतानन्द सदीप्सितप्रभो कृतागसं मा वै विश्वभावना अजानता देवना परमानुभावं कृतं मयाकं भवदप्रियाणां विदेहि तस्यापचितिं विदानामुच्यते न्यूदिते नारगोपी श्रीभगवानुवाच अहं भक्तपराधीनो ह्यास्वतन्त्र इव द्विजा साधुभिर्ग्रस्तहृदयो भक्तेर्भक्तजनप्रियः नाहमात्मानमाशासे मद्भक्ते साधुभिर्विना श्रियं चात्यन्तिकीं ब्रह्मन् येषां गतिरहं परा ये नारागारपुत्राप्तान् प्राणान् वित्तमिमं परं कित्वा मां शरणं याना कथं तां त्यक्तुमुल्सये मयि निर्बद्धहृदयाः साधवः समदर्शनाः वशीकुर्वन्ति मा भक्त्या सश्रियः सत्पदिं यदा मल्सेवया प्रतीतं च सालोक्यादिचतुष्टयं यच्छन्ति सेवया पूर्णः कुतोऽन्यत्कालविद्रुतं साधवो हृदयं मह्यं साधूनां हृदयं त्वहं मदन्यत्तेन जानन्ति नाहं तेभ्यो मनागवे उपायं कथयिष्यामि तव विप्रसृष्यतद् अयं ह्यात्माविचारस्ते यदस्तं साधु वै भवान् साधुषु प्रहितं तेजः प्रहर्तुः कुरुते शिवं तपो विद्या च विप्राणान् निःश्रेयसकरे युभे तयेव दुर्विनीतस्य कल्पेते कर्तुरन्यदा ब्रह्मन् तद्गच्छ भद्रं ते नाभागधनयन्द्रपं क्षमापय महाभागं तदशान्तिर्भविष्यति श्रीकृष्णार्पणमस्तु श्रीमद्भागवते महापुराणे पारंस्यां संहितायां नवमस्कन्धे अम्बरीषचरिते चतुर्थोऽध्यायः सर्वत्र गोविन्दनाम संकीर्तनं गोविन्द गोविन्द।